దశకం 9. స్థితస్స కమలోద్భవస్తవ हि नाभिपङ्केरुहे कुतस्त्विदमम्बुदा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् कयेष कमलोदरे महति निस्सहायो ह्यहं कुतस्विदम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृति निश्चयः स खलु नालरन्ध्राद्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः स्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमाददे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः सकलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचेष्टपरितुष्टदीर्भुजगभोगभागाश्रयम् किरीटमुकुटोल्लसत्कटकहारकेयूरयुग् मणिस्फुरितमेकलं सुपरिवीपिताम्बरं कलायकुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितं श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्व धियमासु मे भुवन निर्मितौ कर्मटाम् इति द्रुहिणवर्णितस्वगुण ब्रह्मिमा पाहि मां लभस्व भुवनत्रयी रचन दक्षतामक्षतां गृहाणमदनुगृहं कुरुत पच्च भूयो विधे भवत्व किल साधनी मयि च भक्तिरत्युत्कटेति उदीर्य गिरमादधा मुदितचेदसंवेदसं शतं कृततपास्ततः सकलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपातसि पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रवृते प्रजानिर्मितौ तदाविध कृपाभरो गुरुमरुत्पुराधीश्वरा त्वमासु परिपाहि मां गुरुदयोक्षितैरीक्षितैः नारायण अखिल गुरो भगवन्नमस्ते।